अतः श्रीनवरत्न स्तोत्रम चिंताकापि न कार्य निवेदितस्माभिः कदापि ते भगवानपि पुष्टिस्थो न करिष्यति लोके किं जगति निवेदनं तु स्मर्तव्यं सर्वथा सर्वेश्वरस्य सर्वात्मा निजे जात करिष्यति सर्वेषां ब्रह्मसम्बन्धो न प्रत्येकमिति स्थितिः अतोऽन्य विनियोगेऽपि चिन्ताकाशस्य सोऽपि चेत् अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनं ये कृशसाकृत्प्राणैः स्तेषा का परिदेवना तथा निवेदने चिन्तन्ति आचार्य श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज समर्थो हि हरिसत लोके सास्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिला सेवाकृति गुरुराज्ञा बाधनं वा हरेच्छया अतः सेवा परं चित्तं विधाय स्थीयतां सुगम चित्तोद्वेगं विधायापि हरेर्यद्यत् करिष्यति तथैव तस्य लीलेति मत्वा चिन्तां ततां जुजेत् तस्मात् सर्वानना नित्यं श्रीकृष्ण शरणं मम वदद्भिरेव सततं स्थेयमित्येव मे मति इति श्रीमद्वल्लभाचार्यविरचितं श्रीनवरत्न स्तोत्रम संपूर्णम। हे श्रीवल्लभ, આપની કૃપાથી મેં શ્રીનવરત્ન સ્તોત્રમ શીખ્યું છે તે હું બોલી છું તેને હું તમારા ચરણોમાં સમર્પિત કરું છું. જ્યાં ભૂલ અપરાધ થઈ હોય તો ક્ષમા કરજો. શ્રી વલ્લભાધીશ કી જય.